एकपञ्चाशत् सर्गः। हनुमदुपदेशः। तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थवदव्यग्रस्तमुवाच दशाननम्। अहं तु ग्रीवसन्देशात् इह प्राप्तस्तवालयम् राक्षसेन्द्र हरीशस्त्वां भ्राता कुशलमब्रवीत्। भ्रातुः शृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यमिह चामुत्र च क्षमम्। राजा दशरथो नाम रथकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वर समद्युतिः। ज्येष्ठस्तस्य महाबाहुः पुत्र प्रियकर प्रभुः पितुर्निदेशान् निष्क्रान्तः प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः। तस्य भार्या वने नष्टा सीतापतिमनुव्रता वैदेहस्य सुता राज्ञो जनकस्य महात्मनः। स मार्गमाणस्तां देवीं राजपुत्रमहासहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेण समागतः। तस्य तेन प्रतिज्ञातं सीताया परिमार्गणम्। सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं। ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं सुग्रीवस्थापितो राज्ये हर्युक्षाणां गणेश्वरः। त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः रामेण निहतः सङ्ख्ये शरेणेकेन वानरः। स सीतामार्गणे व्यग्र सुग्रीव सत्यसङ्गरः हरिं सम्प्रेषयामास दिशः सर्वा हरीश्वरा। तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यदश्चोपरि जाम्बरे। वैनतेयसमाः केचित् तत्रानिलोपमाः असङ्गकतयः शीघ्रा हरिवीरा महाबलाः। अहं तु हनुमान्नाम मारोतस्य औरसस्तुतः सीतायास्तु कृते तूर्णं शतयोजनमायतं। समुद्रं लङ्घयित्वैव तां दिदृक्षूरिहागतः भ्रमता च मया दृष्टा गृहे ते जनकात्मजा। तद्भवान् दृष्ट धर्मार्थस्तपकृत परिग्रहः परदारान् महाप्राज्ञ नोपरोद्धुं त्वमर्हसि। न हि धर्मविरुद्धेषु बहवपायेषु कर्मसु मूलघातिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः। कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शराणामग्रतस्तातुं शक्तो देवासुरेष्वपि। न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन राघवस्य व्यलीकं यः कृत्वा सुखमवाप्नुयात्। तत् त्रिकालहितं वाक्यं धर्ममर्थानुबन्धि च मन्यस्व नरदेवाय जानकी प्रतीदीयताम्। दृष्टा हि यं मया देवी लब्धं यदिह दुर्लभम् उत्तरं कर्म यच्चेषं निमित्तं तत्र राघवः। लक्षितेयं मया सीता तथा शोकपरायणा गृहेयां नाभिजानाति पञ्चाशामिव पन्नगीं। नेयं जरयितुं शक्या सासूरैरमरैरपि निशतं सृष्टमत्यर्थं भुक्तं मन्नमिवौजसा। तपस्सन्तापलब्धस्ते यो अयं धर्मपरिग्रहः न स नाशयितुं न्याय्य आत्मप्राणपरिग्रहः। अवध्यतां तपोवीर्याद् भवान् समनुपश्यति आत्मनः सासुरैर्देवैर्हैतुस्तत्राप्ययं महान्। सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानो न गन्धर्वो न यक्षो न च पन्नगः। तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्मोपसंहारम् अधर्मफलसंहितं तदेव फलमन्वेति धर्मश्चाधर्मनाशनः। प्राप्तं धर्मफलं तावद् भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपत्स्यते। जनस्थानवदं बुद्ध्वा वालिवदं तथा रामसुग्रीवसख्यं च बुध्यस्व हितमात्मनः। कामं कल्वहमप्येकः सवाजीरथकुञ्जरां लङ्कां नाशयितुं शक्तस्तस्यैष तु न निश्चयः। रामेण हि प्रतिज्ञातं
हर्युक्ष गणसन्निधौ उत्सादनममित्राणां सीतायस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यस्यं पुनस्त्वद्विधो जनः यां सीतेत्यभिजानासि येयं तिष्ठति ते वशे कालरात्रितीतां विद्धि सर्वलङ्का विनाशिनीं सदलं कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षममात्मनि चिन्त्यताम् सीतायास्तेजसा दग्धां रामकोपप्रपीडितां दह्यमानामिमां पश्य पुरीं साटप्रतोलिकां स्वानि मित्राणि मन्त्रींश्च ज्ञातीन् भ्रातॄन् सुतान् हितान् भोगान् दारांश्च लङ्कां च मा विनाशमुपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सभूतान् सचराचरान् पुनरेव तथा स्रष्टुं शक्तो रामो महायशाः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रागेषु च सिद्धेषु किन्नरेन्द्रेषु ततत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्येह कृत्वा विप्रियमीदृशम् रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ता समरेषु सर्वे ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रसुरनायको वा स्थातुं न शक्ता युधि रामवद्यम् सौष्ठवोपेतमदीनवादिनः कपे निशम्या प्रतिमो अप्रियं वचः दशानन कोपविवृत्तलोचनः समादिशत्तस्य वदं महाकवेः इति श्रीमद् रामायणे सुन्दरकाण्डे 150 सर्गः।